वने रणे शत्रुजलाग्निमध्ये महोन्नते पर्वतमस्तके वा सुप्तं प्रमत्तं विषमस्थितिञ्च रक्षन्ति पुण्यानि पुराकृतानि। वने भवतु, युद्धक्षेत्रे भवतु, शत्रूणां मध्ये भवतु, जले वा अग्निमध्ये वा उन्नते पर्वतमस्तके वा यत्र कुत्रापि भवतु, जाग्रदवस्थायां वा सुप्तावस्थायां वा विषमावस्थायां वा प्रमादावस्थायां वा यां काम् अपि अवस्थायां भवन्तु, तत्र सर्वत्र अस्माकं रक्षणं करोति पूर्वकृतपुण्यम्। अतः पूर्वकृतानि पुण्यानि सर्वदा अस्मान् रक्षयन्ति। सुप्रभातं, शुभदिनम्।